अतीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सुवरो पूर्वमुच्चार्य वरुणादींस्तदनन्तरम् अनुस्मारः परतरः अर्धेन्दुरसितं तारेण रुद्धं ये तत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अनुस्मारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्दानं संहिता सन्धिः सैषा गणेशी विद्यागणकऋषिः निचुर्गायत्री छन्दः श्रीमः ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुशधारिणं बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवम् आविर्भूतं च सृष्ट्यादौ प्रकृतेत्पुरुषात् परं एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो भ्रातपतये नमो गणपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो।